कवितं भवशङ्कर देशिकमे शरणम् भवता सुहिता भविता निजबोध विचारणसानुमते कलयेश्वर जीव विवेक विदं भवशङ्कर देशिकमे शरणम् तदेव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम पालय मोहमहाजलधिं भवशङ्कर देशिकमे शरणम् सुहृदेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्कर देशिकमे शरणम् जयदीनवितुङ्कलिता कृतयो विचरन्ति महामहसश्चरतः अहिमांशुरिवात्र विभासि गुरो भवशङ्कर देशिकमे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतामयतां नहि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्कर देशिकमे शरणम् विदितानमया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो कृतमेव विधेहि कृपां